श्रीरुद्राध्याय प्रश्नमहामन्त्रस्य अघोर ऋषिः अनुष्टुप्छन्दः सङ्कर्षणमूर्तिस्वरूपो योगावादित्यः परमपुरुषः स एष रुद्रो देवता। नमः शिवायेति बीजम्, शिवधरायेति शक्तिः, महादेवायेति कीलकम्। श्रीशाम्बसदाशिवप्रसादसिद्ध्यर्थे जपे विनियोगः। ॐ अग्निहोत्रात्मने अङ्गुष्ठाभ्याम् नमः। दर्शपूर्णमासात्मने तर्जनेभ्याम् नमः। चातुर्मासात्मने मध्यमाभ्याम्।